सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। नमः सर्वेभ्यः पुनरेकवारं। तर्हि अस्माकम् अध्ययनस्य विषयः अस्ति कारकं। तत्र च कारकप्रकरणे कर्मकारकम् इति मुख्यः विषयः। तत्र बहवः अंशाः सन्ति, तेषाम् अध्ययनम् आरम्भीकृतवन्तः वयं। तत्र अग्रे निजन्तानां विषये किम् इत्यस्य विषयः आसीत्। तस्य गतकक्षायां परिचयमेव अहं कारितवान्। तत्र सः एव विषयः अग्रे सारयामः, तमेव विषयम् अग्रे सारयामः। तर्हि प्रश्नाः सन्ति वा केचन? अस्तु, तर्हि अग्रे वदतु महोदय। एकः प्रश्नः अस्ति। कुरु पाञ्चाल् पदस्य अर्थः इत्युक्ते ग्रामसमूहः इति। नगराणां ग्रामाणां वा समूहः तावद् देशः। देशः इत्यस्य अर्थः किमपि भवितुमर्हति। मम गृहस्य उत्तरभागे देशः अस्ति। देशः इत्युक्ते कश्चन भागः, तस्यापि देशः इति। किन्तु अत्र कः अर्थः विवक्षितः इत्युक्ते यथा भारतदेशः, कुरूणां यः देशः, कौरवाः यत्र वसन्ति स्म तेषां यः देशः, पाञ्चालदेशः, आम्, राज्ञः पाञ्चालराज्ञः देशः यः आसीत् सः देशः। तर्हि एतैः उदाहरणैः किम् अवगन्तव्यम् इत्युक्ते ग्रामाणां नगराणां वा समूहः इत्यर्थे यदा देशशब्दस्य प्रयोगः भवति तत्र सः एव तं गृहीत्वा अस्य सूत्रस्य अर्थम् अवबोधितव्यम्। स्पष्टम्? अस्तु। तर्हि एतावत्पर्यन्तम् अस्माभिः किं पठितं? कर्तुरीप्सितत्वं कर्म इति प्रमुखसूत्रं कर्मणः विषये खलु। तदनन्तरम् अकथितञ्च इत्युक्ते यद्यपि कथितं नास्ति, यथा देवदत्तः विषं भुङ्क्ते, कश्चन जनः ग्रामं गच्छन् तृणं स्पृशति, अत्र अकथितं। तथैव दुहादिधातूनां प्रयोगे यत्र अविवक्षितम् अस्ति किञ्चित् कारकं तस्यापि स्थाने कर्मसंज्ञां भवितुम् अर्हति इत्यस्य उदाहरणानि अस्माभिः दृष्टानि खलु। एतावत्पर्यन्तम् अस्माभिः कर्मकारकप्रकरणम् अधीतम्। स्पष्टम्? अग्रिमः विषयः अस्ति निजन्तविषये। तर्हि तत्र सूत्रं किमस्ति? दृश्यते वा मम स्क्रीन् अत्र? आं दृश्यते। तर्हि अत्र यस्य पठनम् अभवत्, गतिबुद्धिप्रत्यवसानार्थशब्दकर्मा कर्मकाणामणि कर्तासनौ इति। तर्हि किं किं भवति तत्र? गतिः इत्युक्ते गमनं, बुद्धिः अवगमनं, प्रत्यवसानम् इति कश्चन शब्दः, तस्य अर्थः अस्ति भक्षणं, खादनं, तावदेव। शब्दकर्म इत्यनेन किं सूचितम् अत्र? यस्य धात्वर्थस्य शब्दः एव कर्म, शब्दकर्म। तथैव अकर्मकः इति तु स्पष्टमेव। तर्हि एतेषां किम्? एतेषां प्रयोगे अणि यः कर्ता सः कर्ता नौ कर्मकारकं भवति इति दृष्टं। तस्य विषये अग्रे निरूपणमस्ति, पठेम अग्रे। तर्हि विद्यामहोदय आरम्भं करोतु कृपया। महोदय, अग्रे शब्दकर्म इति अर्थः अस्ति वा? अस्ति एव, उदाहरणानि अपि सन्ति। अस्तु। तर्हि यथा वयं गतकक्षायां स्थूलतया दृष्टवन्तः, यदि धातूनां कर्म शब्द एव भवति, उदाहरणार्थं श्लोकं गद्यं पठति। गद्यम् इत्युक्ते किं? शब्दानां समूहः। तस्य केवलं पठनमेव मुखेन। यदि पठति इत्युक्ते किं? तस्य कः अर्थः भवितुम् अर्हति? कश्चन रामायणं पठति इत्युक्ते मुखेन न पठति,
केवलं रामायणं गृहीत्वा तस्य पठनं कृत्वा तस्य अर्थ अवधारणं करोति इत्यपि भवितुम् अर्हति। नो चेत् किं पुस्तकम् उद्घाट्य तत्र ये शब्दाः सन्ति तान् शब्दान् सः पठति इति यदा क्रिया भवति तत्र किं भवति पठधातोः तत्र कर्म किं शब्दाः एव खलु। तस्मिन् अर्थे यत्र धातोः धात्वर्थस्य कर्म शब्दः एव तस्मिन् अर्थे इत्येव। अवगमनार्थं नास्ति अत्र, अवगमनार्थं भिन्नविषयः बुद्धिः इति दत्तमस्ति। शब्दः एव कर्म यत्र सः इति। उदाहरणानि अपि सन्ति, अग्रे द्रक्ष्यामः। इदमत्र अवगन्तव्यम्। धातुगणे पठिताः धातवः शुद्धधातवः इति उच्यन्ते। यथा गच्छति पठति इत्यादौ प्रकृतिभूतो धातुः। अतः अत्र गम् इति भवती कुत्र पठति? मम स्क्रीन् मध्ये यदस्ति तदेव वा अन्यत्र? इदमत्र अवधेयम् अवगन्तव्यं। सत्यं, किन्तु स्क्रीन् मध्ये यत् दृश्यते तस्मादेव पठति वा? पठन्नस्मि। अस्तु अस्तु, अत्र पठतु एकवारं। पठितुं शक्नोमि महोदय। अत्र यदा शक्यते चेत् अत्र पठतु। अत्र केचन नूतनाः शब्दाः सन्ति। अस्तु अस्तु महोदय। धातुगणे पठिताः धातवः निच् प्रत्ययरहिताः शुद्धधातवः इति उच्यन्ते। यथा गच्छति पठति इत्यादौ प्रकृतिभूतो धातुः निच् रहितः। कः अर्थः? निजन्त निजन्त निज नास्ति, निज नास्ति, तदेव निज रहितः, निज प्रत्ययरहिताः, ते शुद्धधातवः इति उच्यन्ते। शुद्धः इत्युक्ते किं? तत्र निच् नास्ति इत्येव। नास्ति। कश्चन नेगेशन् रूपेण दत्तम्, अत्र सत्यं सामान्य सरलरीत्या दत्तं। सत्यं सत्यम्। अत्र काचन विशेषशुद्धिः नास्ति, निच् नास्ति इत्येव सूच्यते शुद्धधातवः इत्यनेन। अतः अत्र गम् इति फट् इति च शुद्धो धातुः इति उच्यते। शुद्धधातुः एव अन्यन्तः इत्यपि व्यवह्रियते। तस्य कः अर्थः? शुद्धधातुः अन्य नाम तस्य अपरं नाम अण्यन्तः, अण्यन्तः। तर्हि अत्र किं भवति? अण्यन्तः इत्युक्ते किम्? ण्यन्तः इत्युक्ते निजन्त रहितः। इत्युक्ते निजन्तः न रहितः, निजन्तः, परन्तु अण्यन्तः इत्युक्ते निजन्तः नास्ति। न एकनिमिषम्। ण्यन्तः इत्युक्ते पठति गच्छति इति धातुः शुद्धरूपं। न न न न न न नी अन्तः ण्यन्तः। स्पष्टं? तर्हि ण्यन्तः इत्युक्ते निजन्तः, निजन्तः समानमेव। निजन्तः, ण्यन्तः, नियन्तः। उदाहरणार्थं गम्यते, पठ्यते। पठि इति धातुः, गमि इति धातुः, खादि इति धातुः। एते अपि धातवः एव, निजन्ताः, सनाद्यन्ताः धातवः इत्यनेन यद्यपि धातुपाठे केवलं पठ्, गम्, खाद् इत्येतेषाम् आवलिः, अत्र निच् प्रत्ययः निच् प्रत्ययस्य स्थापनं भवति खलु। तेन किं भवति? अयं नूतनधातुः उत्पाद्यते। महोदय, पठि वा पाठि वा महोदय? पठि वा पाठि वा? सत्यं सत्यं, पाठि पाठि भवति, सत्यं। गमि तु गमि एव, किन्तु पठ् इत्यस्य पाठि भवति। उत्तमं। तर्हि अत्र किं भवति?
पठ धातुः अपि अस्ति। कुत्र अस्ति अयं धातुः? शुद्धधातवः धातुपाठे अस्ति। धातुपाठे। तस्मात् कारणात् अयं धातुः किम् औपदेशिकधातुः इत्यपि वदति। औपदेशिकः धातुः इत्युक्ते किम्? अस्य धातोः उपदेशः अभवत्। उपदेशः इत्युक्ते किम्? अष्टाध्यायी अष्टाध्याय्यां धातुपाठे अयं धातुः अस्ति। तर्हि अयं धातुः महर्षिपाणिनिना धातुपाठे उपदिष्टः। तर्हि औपदेशिकधातुः, औपदेशिकः धातुः। स्पष्टम्? ये धातवः धातुपाठे सन्ति तेषाम् अपरं नाम औपदेशिकाः धातवः, तावदेव। तर्हि तेषां धातूनां किं भवति? सनाद्यन्ताः इति प्रत्ययाः सन्ति। तेषु णिच् इति अन्यतमः प्रत्ययः। सनादिप्रत्ययाः सन्ति, येषु णिच् इति एकं प्रत्ययः। तत्र प्रायः 12 वा प्रत्ययाः सन्ति। तेषु णिच् इति सनादिप्रत्ययः। णिच् इति एकः प्रत्ययः। स्पष्टम्? तर्हि अत्र णिच् प्रत्ययस्थापनेन किं भवति? पठ धातुः औपदेशिकः, तस्मात् पाठी इति उत्पाद्यते। पठ अनन्तरं णिच् इति प्रक्रियां जाता। अन्यत्र किमपि कार्यं भवति तत्र अत उपधायाम् इति प्रायः सूत्रेण अस्य दीर्घत्वं भवति, वृद्धिः भवति। तेन पाठी इति। णिच् इत्यस्य तु केवलम् इकार एव अवशिष्यते, तद्वयं जानीमः। चुटो इत्यनेन णकारस्य, हलन्त्यम् इत्यनेन चकारस्य इत्संज्ञां भूत्वा लोपः भवति। अन्ततो गत्वा इकार एव अवशिष्यते। अन्यत् कार्यं भूत्वा पाठी इति धातुः उत्पाद्यते। स्पष्टम्? तर्हि अयं नूतनः धातुः, किन्तु अयं धातुः धातुपाठे नास्ति, औपदेशिकः नास्ति। तर्हि अयं धातुः आतिदेशिकः इति वदति। आतिदेशिकः। स्पष्टम्? आतिदेशिकः इत्युक्ते औपदेशिकः नास्ति, अतिदेशः भवति। तस्मात् आतिदेशिकः धातुः। अयं विषयः स्पष्टः वा? के धातवः औपदेशिकाः, के आतिदेशिकाः? हा। तर्हि अत्र अन्यः विषयः किमस्ति? अत्र उदाहरणं णिच्। ण्यन्तः इत्युक्ते किम्? निजन्तः। तर्हि पाठी इति कीदृशः धातुः? निजन्तः। उत्तमम्, उत्तमं। पाठी इति निजन्तः, नो चेत् ण्यन्तः इति वक्तुं शक्नुमः। निजन्तः अथवा ण्यन्तः, एतस्य उदाहरणानि। केवलं पठ इति लिखामि, गम् इति लिखामि, तर्हि ते धातवः कीदृशाः? औपदेशिका शुद्धधातवः। सत्यं सत्यम्। औपदेशिकाः आतिदेशिकाः इति एकः प्रकारः विभागस्य। निजन्तः इति एकः प्रकारः। तस्य विरुद्धार्थं किं भवति? अन्यन्तः। अन्यन्तः। अनिजन्तः उदाहरणार्थं, नो चेत् अण्यन्तः। स्पष्टं? हा। तर्हि ण्यन्तः पाठिगमिखादि, अण्यन्तः पठगमखाद्, तादृशम्। अस्य एव अपरं नाम शुद्धधातुः। किमर्थं शुद्धः? तत्र णिच् प्रत्ययः नास्ति, तावदेव। स्पष्टम्? अतिदेशः इत्युक्ते किम्? तर्हि उपदेशः नास्ति तत्र। अति इत्युक्ते तं अतिक्रम्य इति। अतिक्रम्य इत्युक्ते? अतिक्रम्य इत्युक्ते तस्मात् परं गच्छति इति। अस्तु। तस्मात् परम् औपदेशिकाः केचन धातवः तान् अतिक्रम्य तेभ्यः उपरि इति गत्वा आतिदेशिकः, यथा सनाद्यन्तः। तर्हि शुद्धधातुः पठगम खाद्, पठ गम खाद् इत्यादयः। निजन्तः अशुद्धधातु इति न उक्तमस्ति कुत्रापि,
अत्र अस्माकं ग्रन्थे किम् अस्ति पुनरेकवारं द्रक्ष्यामः। धातुपाठे धातुगणे पठिताः धातवः निच् प्रत्ययरहिताः शुद्धधातवः। तर्हि औपदेशिकाः धातवः अन्यत् नाम शुद्धधातवः। यथा गच्छति पठति इत्यादौ प्रकृतिभूतो धातुः निच् रहितः। अतः अत्र गम् इति पट् इति च शुद्धधातुः इति उच्यते। शुद्धः धातुः इति उच्यते। शुद्धधातुः एव अण्यन्तः इत्यपि व्यवह्रियते व्यवहारः भवति। अण्यन्तः ण्यन्तः नास्ति, अण्यन्तः। स्पष्टम्? एतावत् पर्यन्तं टर्मिनालजि स्पष्टं वा? अग्रे पठतु तर्हि महोदय। शुद्धेभ्यो धातुभ्यः प्रेरणार्थे निच् प्रत्ययो विधीयते। तदा ते धातवः ण्यन्ताः निजन्तप्रत्ययान्ताः भवन्ति। यथा गमयति, पाठयति, भोजयति इत्यादौ प्रकृतिभूतो धातुः निच् सहितः। अतोऽत्र गमि इति पाटी इति भोजी इति निच् प्रत्ययेन सहिताः इति कृत्वा ण्यन्ताः इति उच्यन्ते। इदानीं स्पष्टं खलु? आम्। गमि पाठी भोजी इति निच् प्रत्ययेन सहिताः इति कृत्वा ण्यन्ताः इति उच्यन्ते। निच् अन्ताः ण्यन्ताः। स्पष्टं? अन्यन्तानां धातूनां कर्ता प्रयोज्यकर्ता इति उच्यते। ण्यन्तानां धातूनां कर्ता प्रयोजककर्ता इति व्यवह्रियते। यथा बालः विद्यालयं गच्छति इत्यत्र बालः प्रयोज्यकर्ता। पिता बालं विद्यालयं गमयति इत्यत्र पिता प्रयोजककर्ता। तर्हि अत्र अन्ये द्वे पदे आगते अत्र केते इत्युक्ते प्रयोज्यकर्ता प्रयोजककर्ता। एते द्वे नूतने पदे। तेषां किं प्रयोजनं? तयोः किं प्रयोजनं? पिता बालं विद्यालयं गमयति। अत्र पितुः कीदृशं कार्यं? सः प्रयोजकः इत्युक्ते प्रयोजनमस्ति तस्य किञ्चित्, बालेन विद्यालयं गन्तव्यम् एतादृशम् इति चिन्तयितुं शक्नुमः। तर्हि अत्र पिता प्रयोजककर्ता। अर्थः स्पष्टं वा? पिता बालं विद्यालयं गमयति इत्यत्र पितुः किञ्चित् प्रयोजनमस्ति, सः पिता प्रयोजककर्ता इति चिन्तयन्तु। यदि अत्र पिता प्रयोजककर्ता चेत् बालः विद्यालयं गच्छति इत्यत्र बालः प्रयोज्यकर्ता इति। केवलं बालः विद्यालयं गच्छति इति दृष्ट्वा किमर्थं बालः प्रयोज्यकर्ता इति भ्रमः भवितुमर्हति। स्पष्टं? पिता बालं विद्यालयं गमयति इत्यत्र पिता प्रयोजककर्ता इत्यनेन ज्ञानेन बालः विद्यालयं गच्छति इत्यत्र बालः प्रयोज्यकर्ता इत्यस्य अवगमने सुलभता भवितुमर्हति। स्पष्टं खलु? कश्चन प्रश्नः अत्र? नास्ति महोदय। तर्हि अग्रे भवती एव पठतु। एवञ्च गत्यर्थकानाम् अवगमनार्थकानां भक्षणार्थकानां शब्दकर्मणाम् अकर्मकाणाञ्च प्रयोज्यकर्ता प्रयोजककर्तुः क्रियां प्रति कर्मसंज्ञको भवति इति सूत्रस्य फलितोऽर्थः। तर्हि सूत्रे किम् अस्ति इत्यस्य स्थूलतया निरूपणम् अत्र भवति। गत्यर्थकानां गति बुद्धि प्रत्यवसान शब्दकर्म अकर्मकाणां नौ यः कर्मकाणाम् अणिकर्तास नौ इति दत्तमस्ति। तस्य निरूपणम् अत्र उदाहरणेन स्पष्टता भवति। तत्र अग्रे सरेम। जेके महोदय पठतु। बालः विद्यालयं गच्छति। प्रश्नः वा? एकनिमिषं। प्रश्नः वा? नी
इति प्रत्यये निच् धातुः एव अस्ति वा महोदय? नि आदि प्रत्ययानां अन्यः प्रत्ययः अपि अस्ति वा? नि आदि न्यादि कुत्र अस्ति अत्र? निच् इति नि आदि प्रत्ययः किल? न न न न, निच् इति प्रत्ययः एव। निच् इति प्रत्ययः, तत्र नकारः आदिवर्णः। आमामाम् आम् हा हा, तर्हि तादृशम् अन्यः प्रत्ययः अपि अस्ति वा? नकारेण आरप्स्यते तादृश वा? द्रष्टव्यं, स्मरणे तु नास्ति। निच् भगिनी न श्रूयते, वेरी माइल्ड। भवत्याः प्रश्नः आसीत् निच् प्रत्यये प्रथमवर्णः णकारः, मूर्धन्यणकारः खलु? तर्हि एतादृशः णकारेण आरभ्यमानाः अन्ये प्रत्ययाः सन्ति वा न वा इति। तर्हि मम स्मरणे तु नास्ति, किन्तु भवेत्, द्रक्ष्यामः। किन्तु तस्य अत्र किञ्चित् प्रयोजनं नास्ति भवति। अत्र नकारेण आरम्भः इत्यनेन किञ्चित् विशेषः नास्ति अत्र। केवलं जिज्ञासया एव पृष्टा वा? अस्तु महोदय। अस्तु, जेके महोदय पठतु अग्रे। बालः विद्यालयं गच्छति, पिता बालं विद्यालयं गमयति। अत्र प्रधानवाक्ये अण्यन्तस्य शुद्धधातोः कर्ता बालः। प्रथमवाक्ये अतः सः प्रयोज्यकर्ता। द्वितीये वाक्ये ण्यन्तस्य गमयति कर्ता पिता, अतः प्रयोजककर्ता। गत्यर्थकधातुप्रयोगात् प्रयोजककर्तुः पितुः गमन प्रेरकक्रियां प्रति प्रयोज्यकर्ता बालः कर्म भवति प्रकृतसूत्रेण। विद्यालयस्य तु कर्तुरीप्सितमम् इति सूत्रेणैव कर्मसंज्ञा, उभयत्रापि कर्मणि द्वितीया इति सूत्रेण द्वितीया। स्पष्टं। प्रथमे वाक्ये बालः अस्ति, बालः कर्ता अस्ति। अत्र ण्यन्तः अस्ति वा अण्यन्तः? अण्यन्तः शुद्धधातुः अण्यन्तः। तस्य कर्ता बालः, कीदृशः? प्रयोज्यकर्ता। द्वितीयवाक्ये ण्यन्तः धातुः, तस्य कर्ता पिता। तर्हि पिता किं भवति? पितुः किं? प्रयोजककर्ता इति संज्ञा। एतदेव। तर्हि अनन्तरं किं भवति? अत्र धातुः गत्यर्थकः अस्ति। अयं विशेषः। अत्र धातुः गत्यर्थकः अस्ति। गमनक्रिया सूचिता खलु गम धातुना। गत्यर्थकधातुप्रयोगात् प्रयोजककर्तुः पितुः गमनप्रेरणक्रियां प्रति प्रयोज्यकर्ता बालः कर्म भवति प्रकृतसूत्रेण। प्रकृतसूत्रेण इत्युक्ते यस्य सूत्रस्य पठनं भवति अत्र, तं सूत्रं प्रकृतसूत्रं। करंट सूत्रं प्रकृति इत्युक्ते द वन दैट इज इन कॉन्टेक्स्ट। तर्हि अनेन सूत्रेण किं भवति? प्रयोज्यकर्ता प्रयोजककर्तुः प्रति कर्मत्वं प्राप्नोति इत्येव। विद्यालयस्य किं भवति? कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मसंज्ञा। अनन्तरं किं भवति? विद्यालयस्यपि कर्मसंज्ञा कर्तुरीप्सिततमं कर्म, बालस्य कर्मसंज्ञा प्रकृतसूत्रेण। द्वयोः अपि अन्ततो गत्वा कर्मणि द्वितीया इति सूत्रेण द्वितीया विभक्ति। स्पष्टम्? न्यू टर्म्स् आर् क्लियर्? तर्हि अग्रे शैलजा महोदय पठतु। छात्रः श्लोकार्थं बोधति। गुरुः छात्रं श्लोकार्थं बोधयति। अत्र प्रथमवाक्ये छात्रः प्रयोज्यकर्ता,
द्वितीयवाक्ये गुरुः प्रयोजककर्ता। एकनिमिषम्। दृश्यते वा? क्षम्यताम्, अत्र एकनिमिषं, पेज् 1। बुद्ध्यर्थकधातोः अवगमनार्थकधातोः प्रयोगात् प्रयोजककर्तुः गुरोः प्रेरणाक्रियां प्रति प्रयोज्यकर्ता छात्रः कर्म भवति प्रकृतसूत्रेण। श्लोकार्थस्य तु कर्तुरीप्सिततमम् इति सूत्रेण कर्मसंज्ञा उभयत्रापि ततो द्वितीया कर्मणि द्वितीया इति सूत्रेण। सत्यं। तर्हि अत्र प्रधानकर्म किं वक्तुं शक्नुमः अस्मिन् उदाहरणे? बालः अस्मिन् उदाहरणे गुरुः छात्रं श्लोकार्थं श्लोकार्थं बोधयति। बोधयति। आम्, तर्हि बोधयति इत्यस्य प्रधानकर्म किम्? श्लोकार्थं श्लोकार्थं बोधयति। श्लोकार्थं। श्लोकार्थं सत्यं। प्रधानकर्म। तर्हि श्लोकार्थः इति प्रधानकर्म। अनन्तरं प्रयोज्यकर्तुः कर्मसंज्ञा अभवत् इति द्वितीयविषयः। कर्तुरीप्सिततमं कर्म इति सूत्रेण यस्य कर्मसंज्ञा तत्कारकं प्रधानकर्म इति चिन्तयामः। स्पष्टम्? अग्रे युबि महोदय पठतु कृपया। अस्तु। शिशुः ओदनं भुङ्क्ते, माता शिशुं ओदनं भोजयति। अत्र प्रथमवाक्ये शिशुः प्रयोजकर्ता, द्वितीयवाक्ये माता प्रयोजकर्ता। कर्त्री, प्रयोजककर्त्री। कर्त्री क्षम्यताम्। भक्षणार्थक धातोः प्रयोगात् प्रयोजकर्त्र्याः भोजन प्रेरणक्रियां प्रति प्रयोज्यकर्ता शिशुः कर्म भवति प्रकृतसूत्रेण। ओदनस्य तु कर्तरि ईप्सितं कर्म इति सूत्रेण कर्मसंज्ञा उभयत्र अपि ततो द्वितीया कर्मणि द्वितीया इति सूत्रेण। तर्हि अत्र निचः प्रयोगः किमर्थम् अभवत्? अत्र प्रेरणार्थे खलु, अत्र प्रेरणार्थे निचः प्रयोगः। तर्हि अत्र भोजनप्रेरणक्रिया भोजयति, अत्र भोजी इति धातुः, तस्य तत्र का क्रिया? भोजी इति धातौ भोजनप्रेरणक्रिया, भोजनप्रेरणक्रिया। स्पष्टं? भोजी धातु। केवलं भुज धातु अस्ति चेत् तत्र का क्रिया? भोजनक्रिया। भुङ्क्ते इत्यत्र भुज धातुः, तत्र का क्रिया? भोजनक्रिया। किन्तु भोजी इति धातौ का क्रिया? भोजनप्रेरणक्रिया। प्रेरणार्थे भुज धातोः निच् प्रत्यय विहितः भूत्वा भोजी इति धातुः, तस्य तत्र भोजनप्रेरणक्रिया। कस्य कस्य एषा क्रिया? मातुः खलु। मातुः भोजनप्रेरणक्रिया। अस्यां भोजनप्रेरणक्रियां प्रति कर्मत्वं कस्य? शिशोः। प्रयोज्यकर्तुः शिशुः कर्मत्वं भवति। कस्यां क्रियां प्रति? भोजनप्रेरणक्रियां प्रति। अयं विषयः। तर्हि ओदनस्य किं? कर्तुरीप्सिततमं कर्म इति सूत्रेण ओदनस्य कर्मसंज्ञा। द्वयोः कर्मणि द्वितीया इत्यनेन द्वितीया विभक्तिः। महोदय कृपया अत्र सूत्रम् अस्ति किल, अणौ यः कर्ता स नौ कर्म स्यात्। अत्र भवान् किञ्चित् तत् अणौ इत्युक्ते किम्? अण्यन्त धातौ। अणौ इत्युक्ते अण्यन्त धातौ। अत्र अण्यन्त किं? भुङ्क्ते। स्पष्टम्? अणौ इत्युक्ते न णौ, नि इति निच्। नौ इत्युक्ते किं? निच् अस्ति चेत् निचि इति चिन्तयतु। लिखामि वा एकवारम्?
निच् इति प्रत्ययः खलु। तर्हि निच् यत्र भवति इति किं निचि इति वक्तुं शक्नुमः। तस्य च अपरं नौ इति चिन्तयतु। यत्र निच् अस्ति तत्र नौ, यत्र निच् नास्ति तत्र किम् अणौ। तर्हि अणौ इत्युक्ते किं शुद्धधातु प्रयोगे इति अर्थः। स्पष्टम्? नौ इत्युक्ते निच् निचि तावदेव। तर्हि अणौ यः कर्ता इत्युक्ते किं शिशुः, क्षम्यतां, शिशुः ओदनं भुङ्क्ते, एतावदेव खलु। अत्र अयं प्रयोगः नौ वा अणौ वा? अत्र अणौ वा नौ अणौ खलु। अणौ। तर्हि अत्र प्रश्नः अणौ यः कर्ता इति प्रश्नः। तर्हि अणौ कः कर्ता? कर्ता शिशुः। अणौ कः कर्ता इति लिखामि। कः कर्ता, क्षम्यताम्। किमुत्तरं प्राप्यते अत्र? शिशुः। सत्यम्। अणौ कः कर्ता? शिशुः। तर्हि मात्रा किं भवति? माता शिशुम् ओदनं भोजयति। अत्र नौ वा अणौ वा? नौ। हा, तर्हि नौ कः कर्ता अत्र? नौ कर्ता माता। उत्तमम् उत्तमम्। तर्हि अत्र अणौ यः कर्ता तस्य किं जातम् अत्र? अणौ यः कर्ता स नौ कर्म। सत्यं। तर्हि अणौ यः कर्ता सः नौ कर्मत्वं प्राप्नोति। अणौ कः कर्ता? शिशुः। सः शिशुः नौ कर्मसंज्ञां प्राप्नोति। तावदेव। कदा? सर्वत्र इति न। सर्वत्र इति नास्ति, सर्वेषु धातेषु प्रत्यय। सत्यं। केवलं केषुचित् धातुषु केषाञ्चित् धातूनां प्रयोगे एव अणौ यः कर्ता सः नौ कर्मसंज्ञां प्राप्नोति। केषां धातूनां प्रयोगे इत्युक्ते गति बुद्धि प्रत्यवसान शब्दकर्म अकर्मकाणां नौ अणि यः कर्ता सः नौ कर्मसंज्ञां प्राप्नोति। स्पष्टम्? अकर्मकाणां तत्र कर्मसंज्ञा कथं भवति? आगच्छति उदाहरणम् आगच्छति। एतावत्पर्यन्तं किं दृष्टम् अस्माभिः? गत्यर्थकधातूनां बुद्ध्यर्थकधातूनां तदनन्तरम् इदानीं किं दृष्टम्? प्रत्यवसानं। सत्यं। इति प्रत्यवसानस्य उदाहरणं। प्रथम उदाहरणं गत्यर्थकस्य, द्वितीय उदाहरणं बुद्ध्यर्थकस्य, तृतीय उदाहरणं प्रत्यवसानार्थकस्य। स्पष्टम्? अग्रिमं किं? शब्दकर्मकाणां खलु। तदनन्तरम् अकर्मकाणां। शनैः गच्छामः। तर्हि एतावत्पर्यन्तं स्पष्टं? प्रश्नः? तर्हि अग्रे कः पठति? स्मिता महोदया खलु? अस्तु महोदय। पठतु कृपया। बालः गद्यं पठति। अध्यापकः बालं गद्यं पाठयति। अत्र प्रथमवाक्ये बालः प्रयोज्यकर्ता, द्वितीयवाक्ये प्रयोजककर्ता अध्यापकः। शब्दकर्मकधातोः शब्दकर्मको नाम कः? श्लोकः, गद्यं, मन्त्रः इत्येवमादयः शब्दात्मकाः। श्लोकादिषु शब्दसमूहो ननु भवति। श्लोकादयः यदि धातोः कर्म भवन्ति तर्हि सः धातुः शब्दकर्मकः इत्युच्यते। प्रयोगात् प्रयोजककर्तुः अध्यापकस्य प्रेरणक्रियां प्रति प्रयोज्यकर्ता बालः कर्म भवति प्रकृतसूत्रेण। गद्यस्य तु कर्तुरीप्सिततमं कर्म इति सूत्रेणैव कर्मसंज्ञा भवति। उभयत्रापि ततो द्वितीया कर्मणि द्वितीया इति सूत्रेण। तावदेव।
यथा पूर्वं विद्यामहोदया पृष्टवती शब्दकर्मकधातुः इत्युक्ते किं, तस्य समाधानम् अत्र प्राप्यते। शब्दकर्मको नाम कः? श्लोकः, गद्यं, मन्त्रः इति एवम् आदयः शब्दात्मकाः। श्लोकादिषु किं भवति? शब्दसमूहः। तावदेव। स्पष्टं वा? तर्हि यथा पूर्वं तथैव अत्रापि न कश्चन नूतनविषयः। अग्रिमः अस्ति अकर्मकस्य अकर्मकधातुविषये। तर्हि केन न पठितं एतावत्पर्यन्तम्? अन्य अस्ति वा कोऽपि? गुरुराज महोदय वा अन्यः कोऽपि अस्ति वा न वा? गुरुराज महोदय अद्य न आगन्तुं शक्नोति इति अधुना एव सन्देशं प्रेषितम्। अस्तु अस्तु, तर्हि विद्यामहोदय पठतु तर्हि अग्रे। वृद्धः उपविशति, तरुणः वृद्धम् उपवेशयति। अत्र प्रथमवाक्ये वृद्धः प्रयोज्यकर्ता, द्वितीये वाक्ये तरुणः प्रयोजककर्ता। अकर्मकधातोः प्रयोगात् प्रयोजककर्तुः तरुणस्य प्रेरणक्रियां प्रति प्रयोज्यकर्ता वृद्धः कर्म भवति प्रकृतसूत्रेण। ततो द्वितीया कर्मणि द्वितीया इति सूत्रेण। तर्हि पूर्वं प्रश्नः आगतः खलु, अकर्मकधातूनां प्रयोगे कः प्रश्नः आसीत्? तर्हि एकवारं निरूपणं करोमि, तदनन्तरमपि प्रश्नः अस्ति चेत् चर्चां कुर्मः। अत्र तरुणः वृद्धम् उपवेशयति इत्यस्मिन् वाक्ये वृद्धम् इत्यस्य कर्मसंज्ञा केन सूत्रेण इति प्रश्नस्य चिन्तनं कुर्वन्तु। तरुणः उपवेशयति, उपवेशयति इति कीदृशं? निजन्त प्रयोगः खलु, तत्र प्रेरणक्रिया भवति उपवेशयति। तर्हि उपवेशयति इति निजन्त तु अस्ति, किन्तु अकर्मकधातुः। अत्र यः धातुः सः अकर्मकधातुः। तर्हि उपवेशयति, वृद्धम् उपवेशयति। अत्र वृद्धम् इत्यस्य कर्मसंज्ञा तु भवत्येव इति, कर्मसंज्ञा इति स्पष्टमस्ति अस्माकं पुरतः। केन सूत्रेण इत्यस्य चिन्तनं कुर्वन्तु। अत्र किं दत्तमस्ति? वृद्धस्य प्रकृतसूत्रेण, न तु कर्तुरीप्सिततमं कर्म इति सूत्रेण। सः एव भेदः। सकर्मकधातुः अस्ति चेत् कस्यचित् प्रधानकर्मत्वं भवति, कर्तुरीप्सिततमं कर्म इति सूत्रेण। उपवेशयति इत्यत्र विश् धातुः अकर्मकः, तस्य निजन्तप्रयोगे यथा अत्र अस्माकं पुरतः अस्ति उदाहरणं, तस्मिन् उदाहरणे वृद्धम् इत्यस्य कर्मसंज्ञा प्रकृतसूत्रेण। स्पष्टं वा? प्रश्नः अस्ति वा इदानीमपि? अस्तु, तर्हि आहत्य सूत्रं किं? गति बुद्धि प्रत्यवसान शब्दकर्म अकर्मकाणाम् अणि यः कर्ता स नौ इति। अकर्मकाणाम् अणि यः इति नास्ति साक्षात् सूत्रे, कर्ता स नौ इति। अल्पाक्षरं खलु, तत्र न्यूनैः अक्षरैः सूत्रस्य रचना। गतिबुद्धि प्रत्यवसानार्थ न केवलम् एतेषां धातूनां, समानार्थकधातूनां विषये अपि अस्य सूत्रस्य प्रसक्तिः। गत्यर्थक अर्थ इत्यस्य प्रसक्तिः भवति, अन्वयः भवति। गति अर्थ, बुद्धि अर्थ, प्रत्यवसानार्थ। स्पष्टं वा? तो अत्र गति गमनार्थ नयति अपि प्रायः आगन्तुं शक्नोति, तत्र वार्तिकमस्ति, द्रक्ष्यामः। किन्तु अटति इति चिन्तयतु, भवितुमर्हति। गत्यर्थक बहवः धातवः सन्ति। अस्माभिः प्रायः तस्य न, ते तु सामान्य, किन्तु अन्यपि अस्ति। इङ्खति इति श्रुतं वा?
गमनमेव। बहवः धातवः सन्ति, गत्यर्थकाः बहवः धातवः। प्रायः मम तु अवलोकनमस्ति गत्यर्थकाः धातवः अधिकाः सर्वेषु धातुषु। अस्तु, तर्हि गत्यर्थकाः, बुद्ध्यर्थकाः, प्रत्यवसानार्थकाः, शब्दकर्म शब्द एव कर्म येषां ते अपि अकर्मकाणां च अणी कर्ता सह न इति सूत्रम्। स्मरन्तु सर्वे सूत्रं, तत्र न कश्चन क्लेशकरः अस्ति। यद्यपि सूत्रं दीर्घम् इति दृश्यते, अर्थ अवगमनं यदा भवति तत्र पृथक्तया वयं स्पष्टतया द्रष्टुं शक्नुमः खलु। गति, बुद्धि, प्रत्यवसान, अर्थ, शब्द, कर्म, अकर्मकाणाम् अणी कर्ता स न। स्पष्टं? सरेम अग्रे? हा, प्रश्न वा? प्रत्यवसान इत्युक्ते भोजनं, भक्षणं। That I understand, but how does it break up? तस्य दृष्टव्यमस्ति महोदय मयापि। प्रत्यवसानं प्रायः पारम्परिकतया अस्ति वा तत्र तस्यापि निरुक्तिः अस्ति, व्युत्पत्तिः का इति द्रष्टव्यं। प्रायः पारम्परिक भवितुम् अर्हति। तर्हि अर्थः तु प्रत्यवसानं भक्षणं, खादनम् अस्माकं सामान्यतया चिन्तनं। तर्हि अग्रे कः विषयः? न केवलम् एतेषां धातूनां प्रयोगे किन्तु अन्येऽपि धातवः सन्ति, तेषां प्रयोगे अपि एतादृशः नियमः, अयं नियमः कार्यं करोति। तर्हि यथा एतादृशी स्थितिः अस्ति चेत् किं भवति? वार्तिकम् आगच्छति खलु। वार्तिकम् आगत्य पूरयति, नूतनः अर्थः पूरयति, नूतनम् अर्थं पूरयति। अत्र अस्ति एकं वार्तिकं, जल्पति प्रभृतीनाम् उपसंख्यानम् इति वार्तिकम्। जल्पति प्रभृतीनाम् उपसंख्यानम्, उपसंख्यानम् इत्युक्ते तस्यापि परिगणना कर्तव्या। उपसंख्यानम् इत्यस्य कः अर्थः इत्युक्ते यत्किमपि अत्र उक्तम् अस्ति तस्यापि परिगणना, संख्या इत्युक्ते गणना, परिगणना कर्तव्या। दे शुड आल्सो बी इन्क्लूडेड उपसंख्यानम् इत्युक्ते। स्पष्टं? तर्हि केषाम् उपसंख्यानं? जल्पति प्रभृतीनां। जल्पति इति प्रथमः, तादृश प्रायः अन्ये अपि सन्ति। विलपति, आभाषते, आम्, एतानि एव। जल्पति, विलपति, आभाषते इत्येतेषां कश्चन समूहः इति दृश्यते जल्पति प्रभृति इत्यनेन। अग्रे अपि अस्ति आभाषते, तथैव न तावदेव। जल्पति, विलपति, आभाषते इत्येतेषां प्रयोगे अपि एतत् सूत्रं कार्यं करोति। कथं? गुरुः विद्यार्थिनं किमपि जल्पयति, विलापयति, आभाषयति इति उदाहरणम्। एतादृशम् उदाहरणं नौ अस्ति वा अणौ अस्ति? जल्पति विलपति इति शुद्ध धातोः अन्यन्ताः। अत्र ण्यन्तः, निजन्तरूपम् अत्र। तर्हि अत्र गुरुः प्रयोजककर्ता। सत्यं। विद्यार्थी किमपि जल्पति, अत्र अस्ति खलु। विद्यार्थी किमपि जल्पति, अत्र जल्पति शुद्धधातोः प्रयोगः। विद्यार्थी प्रयोज्य कर्ता, तस्य अत्र कर्मसंज्ञा यथा पूर्वं। स्पष्टं? यद्यपि गतिबुद्ध्यवस्थान, तत्र गतिबुद्धिप्रत्यवसानार्थ शब्दकर्म अकर्मकाणाम् अणि सकर्ताणौ इति सूत्रमस्ति खलु। तत्र एतेषां धातूनां परिगणना नास्ति, किन्तु एतद्वार्तिकम् आगत्य एतेषामपि तत्र एव परिगणना भवतु इति वदति। It's like addendum to the sloka. सत्यं, सत्यं। वार्तिकं तत् कार्यं करोति। एडेंडम पूरयति, किंचित् तत्र उक्तं न वक्तव्यमस्ति तर्हि तदपि करोति कार्यं। क्लेरिफिकेशन, एडिशन, करेक्शन वार्तिकं कुर्वन्ति।
वार्तिकम् इत्युक्ते किम्, अस्य विषये अपि श्लोकः अस्ति, न स्मरामि अहं, द्रक्ष्यामः, किन्तु एतावत् कार्यं वार्तिकानाम् अस्ति एव। एतत् स्पष्टं, जल्पति प्रभृतीनां नूतन नास्ति किमपि विषयः, केवलम् एतेषामपि गणना तत्र भवति इत्येव। तथैव अन्यत् वार्तिकं दृश्येश्च इत्युक्ते किं, दृशधातुः अपि, पश्यति इत्येतेषामपि, उदाहरणार्थं शिशुः शुकं पश्यति, पिता दर्शयति, शुकं दर्शयति, शिशुं शुकं दर्शयति। केवल एडिशन्स्, जल्पति प्रभृतीनां दृशेः च परिगणना भवतु इति वार्तिकद्वयं। किमर्थं वार्तिकद्वयम् एकमेव भवितुम् अर्हति, एतादृशः प्रश्नः भवितुम् अर्हति, किन्तु वार्तिकद्वयम् अस्ति अत्र। सरेम अग्रे। अग्रिमः तस्यैव अत्र निरूपणमस्ति, यथा अस्य पुस्तकस्य शैली अस्ति। पठतु कोऽपि, जे.के. महोदय एव पठतु। गुरुः दृश्यते वा अत्र स्पष्टतया? किञ्चित् सारयामि वा? No, highlight more, focus, zoom in. But is this blocking your view, whatever I'm seeing on my screen? No, I think little more if you can zoom in, or I can read from the book also. Guruhu, विद्यार्थी किमपि जल्पति। गुरुः विद्यार्थिनां किमपि जल्पयति, विलापयति, आभाषयति। अत्र प्रथमवाक्ये प्रयोज्यकर्ता विद्यार्थी, द्वितीयवाक्ये प्रयोजककर्ता गुरुः। जल्पात्यादीनां प्रयोगात् प्रयोजककर्तुः गुरोः प्रेरणक्रियां प्रति प्रयोजककर्ता विद्यार्थी कर्म भवति। जल्पति प्रभृति इति वार्तिकेन। किम् इत्यस्य तु कर्तुरीप्सिततमं कर्म इत्यनेनैव कर्मत्वं। ततः उभयत्रापि द्वितीया कर्मणि द्वितीया इति सूत्रेण। तर्हि किम् इत्यस्य इत्युक्ते किम्? अत्र वाक्ये साक्षात् किं पदमस्ति खलु, किमपि, तस्य किमर्थं कर्मत्वम् इति स्पष्टम्। अत्र किमपि नूतन नास्ति। अग्रे शैलजा महोदय पठतु। शिशुः शुकं पश्यति, पिता शिशुं शुकं दर्शयति। अत्र प्रथमवाक्ये शिशुः प्रयोज्यकर्ता, द्वितीयवाक्ये पिता प्रयोजककर्ता। दृश् धातोः प्रयोगात् प्रयोजककर्तुः पितुः प्रेरणक्रियां प्रति प्रयोज्यकर्ता शिशुः कर्म भवति दृशेश्च इति वार्तिकेन। शुकस्य तु कर्तुरीप्सिततमं कर्म इत्यनेनैव कर्मत्वं। ततः उभयत्रापि द्वितीया कर्मणि द्वितीया इति सूत्रेण। स्पष्टं वा? किमपि नास्ति नूतन। तर्हि एतानि वार्तिकानि, एते वार्तिके किं भवत्ताभ्याम् इत्युक्ते जल्पति, विलापयति, विलपति, आभाषते, तथैव पश्यति इत्येतेषामपि परिगणना अभवत्। तथैव अन्यानि वार्तिकानि अपि सन्ति। ते किं कुर्वन्ति? तानि किं कुर्वन्ति? कुत्र इत्यस्य सूत्रस्य प्रसक्तिः मा भवतु इति वदन्ति। कुत्र एडिशन्स् भवतु, कुत्र नेगेशन् भवतु। नेगेशन् विषये एतानि वार्तिकानि। प्रथममस्ति निवहेर्न इत्युक्ते नि वह अनयोः न। निवहेर्न इत्युक्ते नीत्यस्य वह इत्यस्य न भवतु, मा भवतु इति। तथैव आदिखाद्योः न। अत्र निवहेर्न इति दत्तमस्ति, स्पष्टं। प्रायः वहि इति, किमर्थं निवहेर्न आसीत् इति
द्रक्ष्यामः। निवह्योर्न स्पष्टम्, अत्र टङ्कणदोषः। निवह्योः न, नीवयोः नो न, नी दीर्घमस्ति, क्षम्यताम्, नीवयोः न, नीवह्योर्न। द्वितीया षष्ठी, द्विवचनं षष्ठी विभक्तिरूपम्। धातुद्वयमत्र, नी इति प्रथमः धातुः, वः इति द्वितीयः धातुः, आहत्य किं भवति? नी वहौ, तयोः, नीवह्योः न इति वार्तिकं। स्पष्टं वा? कानि पदानि सन्ति अत्र? स्पष्टं वा न? न, पदत्रयं खलु, पदद्वयमेव, धातुद्वयं धातुद्वयं, तस्य निराकरणं। पदद्वयमेव। नीवह्योः न, सन्धिं भूत्वा नीवह्योर्न। नीवह्योः इत्यत्र धातुद्वयं, नी इति प्रथमः, वः इति द्वितीयः। योः इति तु प्रत्ययः खलु, द्विवचनषष्ठी विभक्तेः प्रत्ययः योः, कव्योः तथा। स्पष्टं? तर्हि आदिखाद्योः न तावदेव। अत्रापि के धातौ, कौ धातु अत्र धातुद्वयम्। आदि प्रथमः, खादि इति अन्यः। तर्हि खाद् धातुः आदत्ते इत्यपि अस्ति। आदत्ते इत्युक्ते खादति इत्येव। खादधातु इति भक्षणार्थे सामान्य धातु खलु, तस्यापि अत्र नेगेशन् तस्यापि नेगेशन् अस्ति अत्र। यथा उदाहरणार्थं माता शिशुः ओदनं खादति इति अस्ति इति चेत् माता शिशुं ओदनं खादयति इति न भवति, न भवति अत्र। किमर्थम्? एतद्वार्तिकमस्ति, द्रक्ष्यामः। तथैव अन्यत् वार्तिकमस्ति, भक्षेः अहिंसार्थस्य न। महोदय, परन्तु अत्र उपरि सप्तमे सेक्शन् मध्ये भागे बालः अन्नं खादति, अत्ति भक्षयति, माता बालेन अन्नं खादयति, आदयति, भक्षयति। सत्यम्, अत्र बालेन न तु बालम्। बालः अन्नं खादति, प्रत्यवसानार्थकः एव खाद् धातुः खलु, प्रत्यवसानार्थकः एव खाद् धातुः, किन्तु अनेन वार्तिकेन तस्य अत्र बाधा भवति। माता बालम् अन्नं खादयति इति न भवति, माता बालम् अन्नं भोजयति इति भवति, किन्तु माता बालम् अन्नं खादयति इति न भवति। अयमेव विषयः। स्पष्टम्? तथैव आदत्ते, क्षम्यताम्, अत्ति, अत्ति इत्यस्य निजन्तरूपम् आदयति, अत्ति इत्यस्य आदयति, तत्रापि अयमेव नियमनम्। तथैव भक्षयति, भक्षधातुः चुरादिगणस्य, तस्य शुद्धधातुरूपे अपि प्रयोगे अपि भक्षयति एव भवति, निजन्ते अपि भक्षयति एव भवति। उदाहरणार्थं चोरः धनं किं करोति? चोरयति। चोरः धनं चोरयति। तत्र चिन्तयतु, चोरस्य कश्चन मित्रम् अस्ति, रमेशः इति चिन्तयतु। रमेशः चोरेण किं कारयति? चोरेण धनं चोरयति। सत्यम्। तत्र वाक्यद्वयोः अपि चोरयति एव अस्ति। स्वार्थे निच् एतेषां धातूनां भवति, तेषां प्रेरणार्थे अपि समानरूपमेव। सन्दर्भं दृष्ट्वा एव वयं वक्तुं शक्नुमः अत्र स्वार्थे वा प्रेरणार्थे इति। स्पष्टं वा? न विषयः। चुरादिगणे दशमे गणे ये धातवः सन्ति तत्र यकारः वा अत्र चुरादिगणे?
चुरादिगणे विकरणप्रत्ययः अकार एव अस्ति, शप् एव अस्ति, किन्तु तत्र निच् आगच्छति, स्वार्थे निच् आगच्छति तत्र। प्रेरणार्थे अपि निच् स्वार्थे आगच्छति तत्र। हा तत्र विकरणप्रत्ययः साक्षात् तु शप् एव। यथा पठपाठ एकवारं दर्शयामि, तत्र प्रायः भ्रमः भवितुमर्हति। पठ इति धातुः भुवादिगणस्य, तत्र विकरणप्रत्ययः कः? पाठी भुवादि अकारः शप्। शप् शप् अनन्तरं तिप् शप् तिप् आहत्य पठ पठति अकारः ति मिलित्वा पठति पठति इति भवति। स्पष्टं? प्रेरणार्थे निच् यदा भवति तदा किं भवति? पाठयति पठ पठ निच् आगच्छति, अनन्तरं शप् अस्ति यथा पूर्वं, तिप् अस्ति, तत्र पठ किं भवति? पठ इत्यस्य पाठ भवति एकेन सूत्रेण। अनन्तरम् एकारः अकारः ति इति अस्ति, तत्र किं भवति? आरम्भे पाठी भवति, क्षम्यताम्, आरम्भे किं भवति? पाठी। महोदय शप् प्लस् निच् वा निच् प्रथमं? निच् प्लस् शप्, पाठी अति। तदनन्तरं किं भवति? पाठी इत्यस्य पाठयति आम्, किमर्थं? पाठे भवति आरम्भे, बिकास् आफ् शप्। सत्यं, सार्वधातुकम् अस्ति, तस्मात् कारणात् सार्वधातुकार्धधातुकयोः इति सूत्रेण गुणकार्यं भवति अन्त्यस्य इकारस्य। अनन्तरं ति भवति, तस्मात् परं पाठ इत्यस्य एचोयवायावः इत्यनेन पाठयति पाठय इति भवति, अय भवति। तदनन्तरं केवलं वर्णमेलनं, किम् उत्पद्यते? पाठयति पाठयति इति अन्तिमं रूपम् इति प्रक्रिया, एषा प्रक्रिया। तर्हि अत्र निच् प्रेरणार्थे आपतितः अत्र प्रेरणार्थे। यदि धातुः साक्षात् दशमगणस्य अस्ति चेत्, चुर् इति अस्ति चेत् तत्र किं भवति? तत्रापि एते एव प्रत्ययाः, किन्तु कः भेदः अत्र इत्युक्ते प्रेरणार्थं स्वार्थे आगतः। स्वार्थे चुर् धातुः चुरादिगणस्य दशमगणस्य, तस्मात् कारणात् तत्र निच् विहितः भवति, स्वार्थे भवति चुरादिगणस्य धातुः इत्यस्मात् कारणात्। तर्हि रूपं तु यथा अस्माभिः दृष्टं तावदेव चोरयति इति भवति। चो इत्यस्य गुणः भवति चोरी भवति, तदनन्तरं चोरे भवति, चोरय भवति, चोरयति इति अन्तिमं रूपं, फलरूपं। चोरयति इत्युक्ते किम्? अत्र प्रेरणार्थे नास्ति। चोरः धनं चोरयति इत्यत्र स्वयमेव चोरयति, सः स्वयमेव चोरः किं करोति? धनं चोरयति। चोरणार्थे या क्रियाः भवितव्या सर्वा क्रिया स्वयमेव सः करोति, सर्वाः क्रियाः सः स्वयमेव करोति। स्पष्टं? न केनचित् अन्येन कारयति। यदि एकः चोरः अन्येन चोरेण चोरणं करोति, कारयति, तत्रापि चोरयति एव इत्येव भेदः। तत्र किं भवति? मध्ये अन्यत् निच् आगच्छति। प्रेरणार्थे यदा भवति दशमगणस्य धातोः, तत्र अन्यः निच् आगच्छति, तस्य लोपः भवति। आम्, प्रक्रियायाम् अन्य निच् आगत्य, द्वितीयः निच् आगत्य तस्य लोपः भूत्वा अन्तिमरूपं चोरयति एव। सेम् नेरनिटिः इति अन्यत् सूत्रमस्ति, तेन द्वितीयस्य निचः लोपः। स्पष्टं वा? तो दशमगणे एव एतत् प्रक्रिया? न, सर्वेषां धातूनां प्रेरणार्थे तु सर्वेषां भवति। आमां, परन्तु स्वार्थे एव एतत् प्रक्रिया दशमगणे। केवलं दशमगणस्य विशेषः अयं विशेषः। तत्रापि प्रेरणार्थे निच् आगच्छति। तर्हि सामान्यनियमः कः? प्रेरणार्थे निच् सर्वत्र, सर्वेषां धातूनां।
स्वार्थे णिच् केवलं दशमगणधातूनाम्। स्पष्टम्? महोदय हा। दशमगणे अपि कश्चित् अन्तर्गणः अस्ति यत्र बहवः णिच् सन्ति, बहवः सन्ति। प्रत्ययः विकल्पेन अस्ति, तत्र णिच् प्रत्ययः नास्ति इति। सत्यं सत्यम् अस्ति, तथा अस्ति, तथा अस्ति। तत्र आत्मनेपदरूपं परस्मैपदरूपं तेषामपि विकल्पाः सन्ति। कुत्र आत्मनेपदरूपं भवति किन्तु निजन्तं नास्ति, कुत्र परस्मैपद भवति किन्तु निजन्तम् अस्ति। तादृशः बहवः विषयाः तत्र सन्ति। चुरादिगणे दशमे गणे अन्तर्भूताः उपगणाः बहवः सन्ति। तस्य विषये इदानीमेव चिन्ता मास्तु। यत्किमपि अहम् उक्तवान् इदानीं सामान्यनियमः। स्पष्टं वा? अस्तु। हा। तर्हि अत्र भक्षयति इति प्रायः चुरादिगणस्य एव। एकवारं पश्यन्तु तर्हि। रूपं दृष्ट्वा तु तद् वयं वक्तुं शक्नुमः चुरादिगणस्य एव इति। तर्हि स्पष्टतार्थम् एकवारं पश्यतु। भक्षयति चुरादिगणे अस्ति। चुरादि एव? भक्ष चुरादि द्वौ गणे अस्ति। किम् उक्तं? भक्षी अस्ति वा किम् अस्ति तत्र? BHAK। अस्तु अस्तु। तर्हि अत्र अयं धातुः भक्ष चुरादि। भक्षयति इति लट्लकार प्रथमपुरुष एकवचनरूपं चुरादि। स्पष्टं? हा। तर्हि अस्माकं विषये भक्षयति, तस्यापि भक्षयति एव भवति, सः भिन्नः विषयः। तर्हि अस्माकं विषये किम् इत्युक्ते अत्र बालेन एव भवति, बालं न भवति। केन वार्तिकेन? अनेन वार्तिकेन। भक्षेः अहिंसार्थस्य। तत्रापि विषयः अस्ति। यदि हिंसाविषये भक्षणं भवति अत्र बालस्य भक्षणं हिंसार्थमस्ति वा? तत्र हिंसा नास्ति किमपि, वयलेन्स् नास्ति किमपि। अत्र कुत्रचित् भक्षणं हिंसार्थे यत्र भवति तत्र प्रयोज्यकर्तुः कर्मसंज्ञा भवति। यदि अहिंसार्थे Non vegetarian feed is forcefully feeding if bhavati, that is different. प्रायः भारतदेशे सत्यं। यदि बालान् पृच्छामः चेत् प्रायः भारतदेशे मातरः सर्वे भक्षयन्ति एव। अस्तु, अर्थः स्पष्टः खलु? तथैव अन्तिमं वार्तिकमस्ति शब्दायतेः न इति। अत्र भवति बालः शब्दायते इत्युक्ते किं? चाइल्ड इज व्हाट यू से babbling, right? The blabber of a child. बालः शब्दायते, माता बालेन शब्दापयति। अत्र किमर्थम् एतद् वार्तिकमस्ति वदतु? यदि एतद् वार्तिकं नास्ति चेत् किं भवति अत्र? बालम्। केन सूत्रेण? कर्तुरीप्सितं कर्म। न न न न, कर्तुरीप्सितं सूत्रं तेन नास्ति खलु। सः विषयः नास्ति अत्र। गतिबुद्धि प्रत्यवसान। गतिबुद्धि। तत्र गति बुद्धि प्रत्यवसान अनन्तरं शब्दकर्म। शब्दकर्म। तर्हि शब्दायते इत्यस्य शब्द एव कर्म इति वक्तुं शक्नुमः। तेन कारणेन बालं भवेत्, किन्तु तथा नास्ति अत्र। अत्र शब्दायते इत्यत्र तादृशम् अर्थ मा भवतु इति सूचना एव एतद् वार्तिकं। शब्दायतेः न। स्पष्टं? भक्षेः अहिंसार्थस्य किमर्थम्? अहिंसार्थस्य चिन्ता मास्तु। भक्षेः न इति उक्तं, किमर्थम्? अत्र गति, अत्रापि भक्ष प्रत्यवसानं भक्षणम्। उत्तमम्। आदिखाद्योः न किमर्थम्? प्रत्यवसानमेव। नीवह्योः किमर्थम्? गति। सत्यं, गत्यर्थकाः। नी
वह धातवः धातौ धातु कत्यर्थकौ स्पष्टं तर्हि अनेन प्रकृतसूत्रेण तत्रापि प्रयोज्यकर्तुः कर्मसंज्ञा भवेत् तस्य नियमनार्थं तस्य अपवादार्थम् एतद् वार्तिकम् तथैव आदि खादि भक्ष एतेषां धातूनां प्रत्यवसानार्थकधातवः एते तेषामपि नियमनं तत्रापि अपवादः स्पष्टं तस्यैव उदाहरणानि दत्तानि अस्ति अत्र महोदय अत्ति खादति अत्ति अपि खादति आम् द्वितीयगणस्य प्रथम एव धातुः अदादिगणस्य प्रथमधातुः आम् अत्ति तस्य प्रायः परस्मैपदीरूपम् आत्मनेपदरूपम् अस्ति आदत्ते इति द्रक्ष्यामि एकवारं द्वितीयगणस्य द्वितीयगणमेव द्रक्ष्यामः साक्षात् अस्ति खलु अत्र अत्र अत् धातु कुत्र गतः द्वितीयगणस्य अदादीनाम् आम् अयमेव प्रथमेव अद् अस्ति अत्र अत्ति इति रूपम् अयमेव धातुः अत् धातुः तस्य आत्मनेपदी नास्ति प्रेरणार्थे तत्र अत्र दत्तं नास्ति आत्मनेपदी अपि नास्ति तथैव आदत्ते कस्य अस्ति आदिति अस्ति वा अद्भक्षणे आदत्ते इति अस्ति खलु आदिति धातु अस्ति वा कस्मिन् गणे search is somehow broken recently शैलजा महोदय पश्यन्तु एकवारं भवत्याः नास्ति दायित्वं किन्तु वदन् अस्मि recently search has some problems here anyway आदत्ते इत्यपि पदमस्ति आदत्ते कस्यचित् पापं न चैव सुकृतं विभुः इति अस्ति खलु भगवद्गीतायाम् अस्तु द्रक्ष्यामि अहमपि तर्हि एतत् स्पष्टं वा एतानि वार्तिकानि तर्हि अत्र तस्यैव निरूपणमस्ति अत्र भृत्यः भारं वहति नयति अत्र नी धातुः वह धातुः तस्य किं भवति भृत्येन इति भवति न तु भृत्यं तव सः एव विषयः तथैव अन्यत्र अन्तिममेकं वार्तिकमस्ति तस् दर्शयामि ऋक्रोऽन्यत्तरस्याम् इति सूत्रमस्ति नवार्तिकं ऋक्रोरन्यत्तरस्याम् इति सूत्रं तत् किं वदति ऋक्रोः अणौ यः कर्ता स नौ वा कर्म स्यात् हरति करोति इत्यनयोः कः भेदः अत्र एकस्मिन्नेव सूत्रे किमर्थं महर्षिपाणिनिना न स्थापितम् इत्युक्ते अत्र अन्यत्तरस्यां विवक्षा अस्ति अत्र ऋक्रो गतिबुद्धि प्रत्यवसान शब्द कर्म कर्मकाणां किं तत्र विवक्षा नास्ति अत्र विवक्षा अस्ति यथा देवदत्तः जलं हरति पिता किं न हरति इत्यस्य कः अर्थः कैरीस् जलं हरति आई थिंक कैरी इज द मीनिंग हियर तर्हि अत्र किं पिता किं करोति देवदत्तेन जलं हारयति पिता देवदत्तं जलं हारयति द्वे अपि रूपे समीचीने विवक्षा अस्ति अन्यत्तरस्यां तथैव कृ धातुः अस्माकं प्रसिद्धः धातुः खलु डुक्रैन् कर्मकरः कटं करोति कटम् इत्युक्ते मैट कर्मकरः कटं करोति मैट ऑन विच यू सिट स्वामी किं कारयति कर्मकरेण कटं कारयति स्वामी कर्मकरं कटं कारयति द्वे अपि रूपे समीचीने तत्र विवक्षा अस्ति अयमेव विषयः स्पष्टं आहत्य कानि वार्तिकानि चिन्तयन्तु एकवारं षड् वा
हा प्रथमसूत्रं तु अस्ति गतिबुद्धिप्रत्यवसान, तद्वयं जानीमः। तदनन्तरं प्रभृति जल्पति प्रभृति इति एकं, दृश्यश्च इति द्वितीयं। तेन किं भवति? एतेषां परिगणना भवति। जल्पति प्रभृतीनाम् उपसंख्यानं दृश्यश्च इति वार्तिकद्वयं किं करोति? एतेषां धातूनामपि तत्र परिगणना भवतु इति वदति। तदनन्तरम् अपवादाः एतैः वार्तिकैः विहिताः। नी वः, आदि खादि, अत् खाद् तथा भक्षधातुः शब्दायते। 1 2 3 4 5 6 1 2 3 4 5 6 स्पष्टं। तदनन्तरं रक्रोण्योत्तरस्यां वैकल्प्यमस्ति तत्र। स्पष्टम्? आहत्य कानि कानि इति? तर्हि तस्य एकवारं अवलोकनं कुर्वन्तु। अत्र एकम् एतद् उदाहरणं दर्शयामि, तदनन्तरं स्थगयामः। पाचकः ओदनं पचति इत्यस्य किं? नौ वी आर् बैक् टु नार्मल् ट्राक् फैनलि। अत्र स्वामी पाचकेन ओदनं पाचयति इत्येव भवति, अन्यत् किमपि न भवति। अयं सामान्यनियमः। पाचकः ओदनं पचति, स्वामी ओदनं पाचयति, केन? पाचकेन। तर्हि अत्र पाचकं न भवति। किमर्थं न भवति? पाचयति भक्षणं नास्ति, भक्षणार्थ नास्ति, गत्यर्थक नास्ति, बुद्ध्यर्थक नास्ति, प्रत्यवसानार्थक नास्ति, शब्दकर्मकः नास्ति, अकर्मकं वै नास्ति। एतादृश बहवः सन्ति, तेषां किं नास्ति, कस्यापि सूत्रस्य प्रसक्तिः नास्ति। तर्हि पाचकेन इति सामान्यनियमः। स्पष्टं? बिकास् वी वेण्ट् आन् द डिटूर् फार् लाङ्गर्, वी फर्गाट् द मेन् हाईवे। दिस् इस् द मेन् हाईवे, सामान्यनियमः। स्पष्टं? तर्हि अत्र स्थगयामः। तदनन्तरं केवलम् अन्येपि विषयाः सन्ति, अनन्तरम् उपपदद्वितीयाः। तर्हि किं कुर्मः? निजन्तस्य अध्ययनम् अभवत्, तस्मात् कारणात् प्रयोगविस्तरे अस्माकं पुस्तकमस्ति खलु, तत्र नवमोऽध्याये एतस्यैव पुनरेकवारं निरूपणमस्ति। अत्र बहु सुन्दरतया दत्तमस्ति। गतिबुद्धि इति प्रथमं सूत्रं, जल्पति प्रभृति दृश्यश्च निवयोर्न आदिखाद्योर्न भक्ष्येरहिंसार्थस्य सर्वेषां सूत्राणां वार्तिकानां च समूहः एकस्मिन्नेव पुटे दृश्यते। अत्र तं दृष्ट्वा अस्मिन् अध्याये ये अभ्यासाः सन्ति तान् गृहपाठरूपेण कुर्वन्तु। अत्र कर्मणि प्रयोगे किं भवति इत्यस्य विषयः अपि अस्ति, यत् अस्माभिः न चर्चितम् अद्य, किन्तु भवन्तः तु जानन्ति एव। कर्तुं शक्नुमः वा अभ्यासरूपेण, गृहपाठरूपेण नवमोऽध्यायस्य अध्ययनम्? अस्तु। अन्ये प्रश्नाः न सन्ति चेत् स्थगयामः। अन्तिमां प्रार्थनां करोतु कृपया। विद्या महोदय। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते, पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। नमः सर्वेभ्यः, धन्यवादाः, पुनर्मिलामः। महोदय, तत्र अन्वेषणसमये उपसर्गरहित